सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात स भूमिग्वं सर्वतच्च पृष्ट्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदग्वं सर्वं यदभूतं यच्च भाव्यं भूतामृतच्च तेषानो यदन्येनातिरोहति एतावानस्य महिमातो जायांस्य पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं देवि त्रिपादोर्दुदयित्पुरुषः पादोऽस्येहाभवत् पुनः ततो व्यक्रामत्सासनानसने अभि ततो विराडजायत विराजोऽधिपुरुषः स जातो अत्यरिच्यत् पश्चात् भूमिमथो पुरः तस्मादज्ञात् सर्वभूतः संवृतं पृथदाज्यं पशुस्तांश्चक्रे वायव्या नारायणाग्राम्याश्च ये तस्मादज्ञात् सर्वभूतः ऋचः सामानि जगिरे छन्द